वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेषां कार्यकर्तॄणां कृते मदीय नमस्कारान् निवेदयामि। गतवर्गे वयं श्लोकान् दृष्टवन्तः। अन्तिमश्लोके पुरुहूतध्वजस्येव इति एकः श्लोकः। पुरुहूतध्वजः पुरुहूतध्वजस्य इति पदस्य प्रमाणम् अत्र पुराणेषु अस्ति। अतः अद्य प्रमाणं दृष्ट्वा अनन्तरम् अद्यतनवर्गं प्रति गच्छामः। पुरुहूतध्वजस्य नाम इन्द्रध्वजस्य इति। पूर्वम् इन्द्रोत्सवः इति उत्सवः, तस्य उत्सवस्य आचरणं जनाः कुर्वन्ति। तेन उत्सव आचरणेन काले वृष्टिः भवति, लोके समृद्धिः भवति, जनानां सुखं भवति। तदर्थं पुराणप्रमाणम् अस्ति। एवं यः कुरुते यात्राम् इन्द्रकेतुर्युधिष्ठिर पर्जन्यः कामवर्षी स्यात् तस्य राज्ये न संशयः। इन्द्रकेतुः नाम इन्द्रध्वजः। इन्द्रध्वजं निमित्तम् उत्सवनिमित्तं यात्रां ये कुर्वन्ति तत्र तस्मिन् सन्दर्भे उत्सव आचरणेन पर्जन्यः कामवर्षी स्यात्। यावत् आवश्यकं तावत् वृष्टिः भवति। अतः तेषां सन्तृप्तिपर्यन्तं वृष्टिः भवति। वृष्टिकारणेन धान्यसमृद्धिः, अतः सर्वेषां जीवने क्लेशः न भवति। अग्रिमश्लोके अस्ति चतुरस्रं ध्वजाकारं राजद्वारे प्रतिष्ठितम् आहुश्चक्रध्वजं नाम पौरलोकसुखावहम्। चतुरस्य आकारयुक्तं ध्वजं, तस्य नाम इन्द्रध्वजम् इति। तस्य ध्वजस्य आरोपणं कुर्वन्ति राजद्वारे। तदा तस्य ध्वजारोहण पूर्वक उत्सवकारणेन पौरलोकसुखावहम्, पौराणां नागरिकानां देशीयानां सुखम् आवहति उत्सवः, इन्द्रोत्सवः। अतः इन्द्रोत्सव आचरणेन जनानां सन्तोषः भवति। तेन कारणेन प्रतिवर्षं जनाः इन्द्रोत्सवम् आचरन्ति। कथं बालकाः, बालिकाः, वृद्धाः, ज्येष्ठाः, युवकाः, युवतयः सर्वे सकुटुम्बम् उत्सवम् आचरन्ति। अतः कदा उत्सवः भवति इति प्रतीक्षमाणाः भवन्ति। यदा उत्सवः भवति तदा सर्वेषां सन्तोषः भवति। अतः एव ननन्दुः सप्रजाः प्रजाः। अतः प्रजाः नागरिकाः, पौराः, सप्रजाः सकुटुम्बं कुटुम्बसहिताः सन्तोषम् अनुभवन्ति, सन्तुष्टाः भवन्ति। अतः यद्यपि एकं वाक्यं वदति
अथवा एकपदप्रयोगं करोति तत्र प्रमाणं भवत्येव। तदर्थमेव अत्र प्रमाणं प्रदर्शितम्। इदानीम् अद्यतन श्लोकं पश्यामः। सममेव समाक्रान्तं द्वयं द्विरदगामिना तेन सिंहासनं पित्र्यम् अखिलं चारिमण्डलम्। पदच्छेदः क्रियते। समम् एव समाक्रान्तं द्वयं द्विरदगामिना तेन सिंहासनं पित्र्यम् अखिलं च अरिमण्डलम् इति पदच्छेदः कृतः। अत्र क्रियापदम् अस्ति समाक्रान्तम् इति, अधिष्ठितम् इत्यर्थः। केन अधिष्ठितम्? तेन रघुमहाराजेन तेन समाक्रान्तम्। द्वयं समाक्रान्तम्। द्वयं किं? सिंहासनम् अरिमण्डलं च समाक्रान्तं। द्वयं समाक्रान्तम्। अत्र सिंहासनं तस्य एक विशेषणमस्ति, पित्र्यं सिंहासनम्। प्रथमश्लोके एव वयं दृष्टवन्तः, गुरुणा दत्तं राज्यम् इति। गुरुणा नाम पित्रा, अतः पित्रा दत्तं राज्यं, तदेव अत्र पित्र्यं। पितुः आगतं पित्र्यं। पित्र्यं सिंहासनं नाम पूर्वं दिलीपमहाराजः शासनं कुर्वन् आसीत्, सिंहासनम् अलङ्कुर्वन् शासनं कुर्वन् आसीत्। इदानीं पुत्राय सः राज्यं दत्तवान्। अतः पित्र्यं सिंहासनं, पितुः सकाशात् आगतम् आसनं सिंहासनं, तस्य आक्रमणं नाम तत्र उपविष्टवान् रघुः। तदेव पित्र्यासनं, पित्र्यं सिंहासनं समाक्रान्तम्। पुनः किं समाक्रान्तं? कारणं द्वयमिति दत्तं। द्वितीयं किम्? अरिमण्डलम्। तस्य एक विशेषणमस्ति, अखिलम् अरिमण्डलम्। सर्वे शत्रुजनाः, तेषां मण्डलं नाम राष्ट्रम्। अरीणां मण्डलम् अरिमण्डलं, शत्रूणां राष्ट्रं च समाक्रान्तम् अधिष्ठितम्। प्रथमं सिंहासने उपविष्टवान्, अनन्तरं शत्रूणां राज्यं स्वीकृतवान् इत्यर्थः वा? न, सममेव। समं नाम अत्र युगपत्, समानसमये। समानसमये एव रघुः पित्रा दत्तं सिंहासनम् अखिलम् अरिमण्डलं च समाक्रान्तम्। रघुना समाक्रान्तं, रघुः उपविष्टवान्, सिंहासने उपविष्टवान् नाम राज्यपरिपालनदायित्वं स्वीकृतवान्। राज्यं नाम पूर्वमेव वयं दृष्टवन्तः, राजकर्म। राजकर्मणि नियुक्तः सः। यदा रघुः नियुक्तः तदा
केवलं स्वकीय राज्यस्य परिपालनम् इति न संपूर्ण हरीणां राज्य परिपालनम् अपि कृतवान्। नाम स्वकीय पौराः जनाः एव रघोः वाक्यं शृण्वन्ति शासनं शृण्वन्ति इति न शत्रवः अपि तस्य वाक्यं श्रुत्वा तदनुगुणं कुर्वन्ति। तदेव सार्वभौमः इति वदामः। सार्वभौमत्वम् अत्र निवेदयति कालिदासः। अतः लघुराज्यस्य शासनं करोति इति न संपूर्ण लोकस्य। यद्यपि शत्रवः सन्ति किन्तु तस्य पराक्रमकारणेन शत्रवः अपि रघोः वाक्यं श्रुत्वा शासनं कुर्वन्ति, रघोः वाक्यपरिपालनं कुर्वन्ति। अतः रघुः समानसमये यदा सिंहासने उपविष्टवान् तदा शत्रूणाम् उपरि अपि, नाम शत्रूणां विषये सः समाक्रान्तः, नाम तस्य तेषां नियन्त्रणं करोति इत्यर्थः। अतः श्लोकस्य तात्पर्यं किं वक्तुम् इच्छति कालिदासः? रघोः सार्वभौमत्वं, संपूर्ण लोकस्य भूमेः सः एव चक्रवर्ती, सः एव परिपालनं करोति, तस्य आज्ञां सर्वे शृण्वन्ति एवं वक्तुम् इच्छति कालिदासः। समानसमये यदा सः दायित्वं स्वीकृतवान् तदा सर्वे जनाः तस्य आज्ञां परिपालयन्ति, शत्रवः अपि इति निवेदयति कालिदासः। तदेव श्लोके अस्ति, समम् एव समानसमये द्वयं समाक्रान्तं। द्वयं किम् इति चेत् पितृयं सिंहासनम् अखिलं हरिमण्डलं च, एतत् द्वयं तेन रघुना कीदृशेन तेन द्विरदगामिना तस्य प्रभावं निवेदयति कालिदासः एतेन पदेन, द्विरदगामिना। द्विरदः नाम गजः, द्विरदः इव गच्छति इति द्विरदगामी, तेन द्विरदगामिना गाम्भीर्येण तस्य गमनं चलनं सर्वं गम्भीरयुक्तं भवति। गम्भीरगमनयुक्तः सः रघुः, तेन द्विरदगामिना। द्विरथैः गच्छति इति द्विरदगामी, तेन द्विरदगामिना। अतः तस्य सैन्यमपि अस्ति, गजसैन्यम्, अतः तादृशमस्ति। यदा सिंहासने उपवेष्टुं सः गच्छति तस्मिन् सन्दर्भे गजाः अपि आगच्छन्ति, अतः गजैः सह गच्छति इति कारणेन सः द्विरदगामी। अनन्तरं तस्य चलनं कथमस्ति? गम्भीरेण सः गच्छति, अतः कथं तस्य गम्भीरार्थम् उदाहरणं वदति, द्विरदः द्विरदः इव गच्छति इति द्विरदगामी, तेन द्विरदगामिना। अतः पराक्रमयुक्तः सः यदा गम्भीरेण गच्छति, गाम्भीर्येण प्रतापेन यदा सिंहासनम् अलङ्करोति, तेन कारणेन तस्य आज्ञां सर्वे पौराः जनाः शृण्वन्ति, आज्ञां परिपालयन्ति, एवं शत्रवः अपि, शत्रुजनाः अपि तस्य आज्ञां परिपालयन्ति। अतः सर्वे तस्य आज्ञां शृण्वन्ति इति, तदेव सार्वभौमत्वम् इति वदामः।
तदेव अस्मिन् श्लोके सः वर्णितवान् अस्ति। इदानीम् अग्रिमं श्लोकं प्रति गच्छामः। यदा रघुः महाराजः जातः, राजसिंहासनम् अलङ्कृतवान्, तदा लक्ष्मीदेवी तस्य उपचारं कृतवती इति कथयति कालिदासः। श्लोकं पश्यामः। छायामण्डललक्ष्येन तम् अदृश्या किल स्वयं पद्मातपत्रेण भेजे साम्राज्यदीक्षितम्। छायामण्डललक्ष्येन तम् अदृश्या किल स्वयं पद्मातपत्रेण भेजे साम्राज्यदीक्षितम् इति। अत्र पद्मा नाम लक्ष्मीः, क्रियापदं तु भेजे। भेजे नाम उपचारं कृतवती इत्यर्थः। अत्र पद्मा भेजे, लक्ष्मीः उपचारं कृतवती। कस्य? क्रम भेजे साम्राज्यदीक्षितम्। साम्राज्यदीक्षितम् इदानीं सः सिंहासने उपविष्टवान्, दायित्वं स्वीकृतवान्। इदानीं महाराजः जातः, तस्य पट्टाभिषेकः जातः। साम्राज्यदीक्षितम्, साम्राज्ये दीक्षितं, साम्राज्यदीक्षितं नाम अभिषिक्तं, तस्य अभिषेकः जातः। साम्राज्याभिषेकः अभवत्। तं रघुं, तं नाम पूर्वं रघुविषये एव वदति किल, अतः तं नाम अत्र रघुं। तं साम्राज्यदीक्षितं रघुं पद्मा लक्ष्मीः भेजे, सेवां कृतवती, उपचारं कृतवती। कथम् उपचारं कृतवती? सामान्यं यदा राजा आगच्छति, परिवारः आगच्छति, अनन्तरं यदा राजा भवति तस्य छत्रधारी एकः भवति। अत्र लक्ष्मीदेवी रघोः कृते छत्रं धर्तुं वाञ्छति। छत्रं स्वीकृत्य छत्रं धरति। अस्तु, लक्ष्मी अत्र अस्ति वा? किन्तु सा न दृश्यते। अस्तु, छत्रं वा दृश्यते? तदपि न दृश्यते। तर्हि कथं वयं वदामः लक्ष्मीदेवी छत्रं धरति इति? एवं वर्णयति कालिदासः। पद्मा पद्मादपत्रेण, पद्ममेव आतपत्रं, पद्मादपत्रं छत्रं, तत् तद्वारा भेजे, साम्राज्यदीक्षितं भेजे। किन्तु लक्ष्मी दृश्यते वा?
लक्ष्मीः न दृश्यते कारणं स्वयम् अदृश्या द्रष्टुं न योग्या नाम अन्यैः न दृश्यते एव तां द्रष्टुं न शक्यते अतः एवं सा अरूपा अस्ति रूपं न धृतवती स्वरूपं न आगतवती अदृश्या स्वयं अदृश्या नाम यदा आवश्यकम् अस्ति तदा दर्शनं ददाति यदा आवश्यकता नास्ति यदि मम स्वरूपं मा भवतु जनाः मा पश्यन्तु इति चिन्तयति तदा अरूपा भवति अतः स्वयं अदृश्या स्वेच्छया सा अरूपा जाता किन्तु तस्याः सान्निध्यम् अस्ति सा तत्र अस्ति तस्याः उपस्थितिः अस्ति किन्तु अन्यैः द्रष्टुं न शक्यते अतः अदृश्या अस्तु छत्रं वा दृश्यते वा पद्मादपत्रेण पद्ममेव आतपत्रमस्ति तस्य दर्शनं कथं तदपि न दृश्यते किन्तु लक्ष्मीदेवी छत्रं धरति इति छत्रधारणं करोति इति कथं वयं जानीमः चेत् अत्र छायामण्डललक्ष्येन इति पद अस्ति छाया इति पदस्य विभिन्नाः अर्थाः सन्ति सूर्यप्रिया छाया सूर्यप्रिया छाया देवी सूर्यस्य पत्नी तदेव सूर्यप्रिया कान्तिः प्रभा प्रकाशः इति अर्थः कान्तिः प्रतिबिम्बं बिम्बं प्रतिबिम्बम् इति वदामः प्रतिबिम्बम् इत्यपि अर्थः अस्ति छाया अनातपः एवं विभिन्नाः अर्थाः सन्ति छाया इति पदस्य इदानीं छायामण्डलं रघोः कान्तिः अद्भुतकान्तिः तदस्ति प्रभा अस्ति अतः प्रकाशः यदा भवति छत्रं यदा भवति तस्य छाया भवति किल अनातपः अतः इदानीं रघुः कान्तियुक्तः अस्ति तस्य प्रभा सर्वत्र व्यापिता अस्ति तस्मिन् सन्दर्भे लक्ष्मीदेवी पद्म आतपत्रं पद्ममेव आतपत्रं पद्मातपत्रं धरति तदपि अदृश्यम् अस्ति किन्तु सा पद्मातपत्रं धरति इति छाया द्वारा वयम् ऊहां कर्तुं शक्नुमः लक्ष्येन अनुमानेन इदानीं वयं पश्यामः गृहेषु वयं गृहस्य अन्तः भवामः बहिः कोऽपि गच्छति किन्तु तस्य रूपं न पश्यामः किन्तु तस्य छायां यदा पश्यामः कोऽपि गच्छति इति वदामः साक्षात् मनुष्यं न दृष्टवन्तः प्रकाशः यत्र भवति तत्र मनुष्यगमनसन्दर्भे छाया भवति छायाद्वारा छाया स्वरूपं ज्ञात्वा वयं कोऽपि गच्छति मनुष्यः गच्छति अथवा जन्तुः गच्छति इति चिन्तयतु जन्तु तद् छाया मध्ये जन्तोः स्वरूपमस्ति ओ शुनकः वा अथवा गोमाता वा गच्छति इति चेत् छायां दृष्ट्वा अनुमानं कुर्मः अत्र
यदा लक्ष्मी देवी पद्मादपत्रं धरति तस्य छाया अस्ति, छाया द्वारा अनुमानं कर्तुं शक्नुमः। अतः लक्ष्मी देवी रघोः सेवां करोति, उपचारं करोति, भेजे इति। अत्र किल इति शब्दः, किल इति पदस्य प्रयोगः कृतः अस्ति। सामान्यम् अलङ्कारशास्त्रे उत्प्रेक्षा अलङ्कार निमित्तम् उपमावाचकम् इति वदामः, तादृशम् अलङ्कारसूचनं भवति। किल शब्दः उत्प्रेक्षालङ्कारस्य सूचनां करोति। सः वास्तविकतया रघुमहाराजः अत्यंत कान्तियुक्तः यदा गच्छति अथवा सिंहासने उपविशति, तस्मिन् संदर्भे तस्य सेवां कर्तुम् उत्सुका लक्ष्मी देवी अथवा साक्षात् आगत्य तस्य आशीर्वचनं कर्तुम् उत्सुका देवी पद्मादपत्रं स्वीकृत्य तस्य उपचारं कृतवती। वस्तुतया रघुः सिंहासने उपविशति, तस्य कान्तिः अस्ति, तस्य कान्तिः अस्ति इति साक्षात् कथनस्य अपेक्षया उत्प्रेक्षया कालिदासः वदति। नाम साक्षात् लक्ष्मीदेवी आगत्य छत्रं धृतवती, तत् छत्रस्य छाया अस्ति, छाया द्वारा ओ लक्ष्मीदेवी आगतवती, छत्रं धृतवती इति ज्ञातुं शक्नुमः। पद्मादपत्रमिति अस्ति, छाया मध्येपि तस्य आकृतिः, छायायाः आकृतिः यदा पश्यामः पद्मस्य इव अस्ति। अतः छत्रस्य स्वरूपमपि अस्ति, अनन्तरं पद्मं यथा भवति तादृश स्वरूपम् अपि अस्ति। अतः तादृशीं छायां दृष्ट्वा सर्वे वयम् ऊहां कर्तुं शक्नुमः। साक्षात् लक्ष्मीदेवी समागत्य पद्मादपत्रं स्वीकृतवती, तद्वारा रघुं भेजे इति। अतः अत्र उत्प्रेक्षालङ्कारः अस्ति, तस्य विवरणम् अग्रे पश्यामः। पुनः श्लोकं पश्यामः। छायामण्डललक्ष्येण तमदृश्याखिल स्वयं पद्मादपत्रेण भेजे साम्राज्यदीक्षितम्। एवं देवतानाम् अनुग्रहः अपि प्राप्तः रघुमहाराजेन इति अनेन श्लोकेन अस्माभिः ज्ञातः। अग्रिमश्लोके कथयति कालिदासः, सरस्वती देवी अपि समागत्य उपचारं कृतवती इति। कथं पश्यामः श्लोकम्। परिकल्पित सान्निध्या काले काले च वन्दिषु स्तुत्यं स्तुतिभिरर्थ्याभिः उपतस्थे सरस्वती। पदच्छेदः। परिकल्पित सान्निध्या काले काले च वन्दिषु स्तुत्यं स्तुतिभिः अर्थ्याभिः उपतस्थे सरस्वती
अत्र क्रियापदम् उपतस्थे। पूर्वस्मिन् श्लोके भेजे इति दृष्टवन्तः, समान अर्थः एव अत्र उपतस्थे। सा रघोः उपचारं कृतवती। का सरस्वती, सरस्वती उपतस्थे। कथम उपतस्थे? पूर्वं लक्ष्मी देवी अदृश्य अरूपा आसीत्, एवमेव सरस्वती अपि अरूपा वा इति चेत् न, सा स्वरूपा। किन्तु यथा वयं पश्यामः चित्रेषु, सरस्वती चित्रं यदा पश्यामः एवं तस्याः रूपं नासीत्। वन्द्यरूपं स्वीकृत्य सा उपचारं कृतवती। वन्दिजनः इति जनाः भवन्ति, ते किं कुर्वन्ति, तेषां कार्यं किम् इत्युक्ते, यदा राजानः भवन्ति अथवा महाराजः भवति, प्रातः काले उत्थानसमयः अस्ति। इदानीं सुप्रभातं यथा भवति देवालयेषु, उत्तिष्ठोत्तिष्ठ गोविंद उत्तिष्ठ गरुडध्वज इति श्लोकं प्रातः काले उषः काले सुप्रभातं भवति। एवं सुप्रभात संदर्भे इदानीं रात्रिवेला गता, प्रभातः आगतः इति वेलां सूचयति। कथं? गीतेन सूचयति। एकं गीतं गीत्वा, हे महाराज इदानीं प्रभातसमयः इति। स्नानसमयः, पूजासमयः, मध्याह्नसमयः, एवं तदा तदा समयसूचनां कुर्वन्ति। यदा घण्टानादः भवति देवालयेषु, तद्वारा वयं जानीमः इदानीम् उषःकालपूजा, इदानीं सायंकालपूजा इति। एवं गीतेन वन्दिजनाः राजानं सूचयन्ति, समयं सूचयन्ति। तदा केवलम् इदानीं प्रभातसमयः इति न वदन्ति। महाराजस्य प्रभावं, महाराजस्य कीर्तिं गीतरूपेण ते गायन्ति। ते एव वन्दिजनाः इति वदामः। इदानीं सरस्वती देवी रघोः, रघुमहाराजस्य प्रशंसां कर्तुं वाञ्छन्ति अत्र आगतवती। वन्दिजनानां रूपं स्वीकृत्य अथवा वन्दिजनानाम् अन्तः सा प्रविष्टवती। अनन्तरं स्वयं स्तुतिं कृतवती। तदेव वन्दिजनेषु परिकल्पित सान्निध्या, तस्याः उपस्थितिः कुत्र अस्ति? वन्दिजनेषु। इदानीं यदा पूजां कुर्मः, इदानीं गणपतिपूजां कुर्मः, केवलम् एका शिला भवति, किन्तु शिलामध्ये वयं मन्त्रम् उक्त्वा सान्निध्यं कुरु इति वदामः। यद्यपि शिला अस्ति, हे गणेश भवान् अत्र भवतु, उपस्थितः भवतु,
भवतः सान्निध्यं भवतु नाम भवतः उपस्थितिः इत्यर्थः। इदानीं वाग्देव्याः सरस्वत्याः उपस्थितिः कुत्र अस्ति? वन्दिजनेषु। नाम वन्दिजनानां रूपेण सा आगतवती अथवा वन्दिजनानाम् अन्तः सा प्रविष्टवती। पूर्वं वन्दिजनाः गायन्ति किन्तु इदानीं साक्षात् वाग्देवी एव गायति। तदेव परिकल्पितसान्निध्या। कुत्र परिकल्पितवती स्वसान्निध्यं? वन्दिषु वन्दिजनेषु। ते किं कुर्वन्ति? स्तोत्रं कुर्वन्ति। स्तुतिभिः अर्थ्याभिः एवं वन्दिजनानाम् अन्तः प्रविष्टवती अथवा वन्दिजन रूपं स्वीकृतवती सरस्वती। सा स्तुत्यं स्तोतुं योग्यं तं रघुं स्तुतिभिः स्तोत्रैः। स्तोत्रे केवलं काल्पनिकपदानि न, सर्वं वास्तविकम्। अर्थ्याभिः सत्यवचनैः सत्यवाग्भिः सा उपतस्थे प्रशंसां कृतवती। वाग्देवी अस्ति, अतः वाचा रघोः प्रशंसां कृतवती। सरस्वती स्तुतिभिः अर्थ्याभिः स्तुतिभिः अर्थयुक्तैः वचनैः गीतैः सा प्रशंसां कृतवती। कं स्तुत्यं स्तोतुं योग्यं स्तोत्रं कर्तुम् अर्हः अस्ति रघुः तं रघुं सा उपतस्थे। काले काले केवलम् एकवारम् इति न, पूर्णसमयं तत्र स्थित्वा सा प्रातःकाले हे महाराज भवान् उत्तिष्ठतु इदानीं सुप्रभातः समयः एवं रात्रिपर्यन्तं सम्पूर्णं सा वन्द्यरूपेण भूत्वा महाराजस्य रघुमहाराजस्य प्रशंसां कृतवती। एवं वर्णयति कालिदासः। परिकल्पित सान्निध्या काले काले च वन्दिषु। यथा कालं प्रातःकालः मध्याह्नकालः सायंकालः रात्रिकालः एवं यदा यदा ते समयसूचनां कुर्वन्ति तस्मिन् तस्मिन् समये सा वन्दिजनरूपेण रघोः प्रशंसां कृतवती। वास्तविक वचनैः अर्थभरितैः वचनैः तथ्यवचनैः स्तुतिं कृतवती। अतः लक्ष्मीदेवी उपचारं कृतवती, वाग्देवी प्रशंसां कृतवती। एवं देवतानुग्रहः रघुमहाराजेन प्राप्तः अस्ति। केवलं जनाः सन्तुष्टाः इति न, ननन्दुः सप्रजाः प्रजाः इति पूर्वम् उक्तवान्। एवं प्रजाः एव सन्तुष्टाः इति न, देवाः अपि सन्तुष्टाः, देव्यः अपि सन्तुष्टाः। अतः ताः साक्षात् समागत्य रघोः कृते अनुग्रहं दत्तवन्तः इति प्रशंसां करोति कालिदासः। अतः लक्ष्मी इति उक्तवन्तः, मम राज्यलक्ष्मी सकलसम्पत् भवति। अतः लक्ष्मीदेव्याः अनुग्रहेण सुभिक्षं भवति। वाग्देव्याः अनुग्रहेण सर्वे जनाः ज्ञानसम्पन्नाः भवन्ति। तदर्थं
द्वयम् उक्तवान्। इदानीम् अग्रिमं श्लोकं प्रति गच्छामः। मनुप्रभृतिभिर्मान्यैः भुक्ता यद्यपि राजभिः तथाप्यनन्यपूर्वेव तस्मिन्नासीत् वसुन्धरा। पदच्छेदं पश्यामः। मनुप्रभृतिभिः मान्यैः भुक्ता यद्यपि राजभिः तथापि अनन्यपूर्वा इव तस्मिन् आसीत् वसुन्धरा। अत्र क्रियापदमस्ति आसीत् इति। का आसीत्? वसुन्धरा आसीत्। इदानीं भूमादेवी वसुन्धरा राज्यलक्ष्मीः पूर्वं साक्षात् लक्ष्मीः। अत्र वसुन्धरा इति पदेन राज्यलक्ष्मीः भूमाता वसुन्धरा आसीत्। तस्मिन् आसीत्। तस्मिन् नाम कस्मिन्? रघुमहाराजे इत्यर्थः। कथमासीत् इति वर्णयति कालिदासः। रघोः पूर्वं राजानः आसन्नेव। ते वसुधायाः संरक्षणं कृतवन्तः एव। तद्वारा ते प्रसिद्धाः अपि। तथापि इदानीं रघुविषये कथम् आसीत् वसुन्धरा? यद्यपि वसुन्धरा भुक्ता शासिता शासनद्वारा परिरक्षिता राज्यलक्ष्मीः कैः राजभिः? कीदृशैः राजभिः? मनुप्रभृतिभिः मान्यैः राजभिः। मानयितुं योग्यैः विशिष्टैः मनुप्रभृतिभिः। सूर्यवंशे प्रथमः मनुः वैवस्वतमनुः। तदारभ्य अन्य राजानः आसन्। तैः मनु आरभ्य मनुप्रभृतिभिः मान्यैः वसुन्धरा भुक्ता अनुभूता नाम शासन द्वारा परिरक्षिता। तर्हि बहुकालात् वसुन्धरा अस्ति किल? सा वृद्धा जाता वा चेत् न। इदानीं सा अनन्यपूर्वा इव। पूर्वं यथा अस्ति तथा न, अत्यन्तनूतना इव। पूर्वम् आसीत् इति कारणेन पुरातना। किन्तु यदा महाराजः रघुः सिंहासनम् अलङ्कृतवान् तदा राज्यलक्ष्मीः नूतना युवती इव आसीत्। अनन्यपूर्वा नाम पूर्वम् आसीत् इति कारणेन सा अत्यंत वृद्धा इति आसीत् वा? न। पूर्व आसीत् इति कारणेन इदानीम् इदमिदानीम् एका अस्ति चेत् कथं भवति? नाम यदा महाराजः रघुः अस्ति, सिंहासने अस्ति, राज्यपरिपालनार्थं दायित्वं स्वीकृतवान्,
तदा नूतनतया राज्यलक्ष्मी आगतवती। तदा किं भवति? सा अत्यन्त नूतना भवति। एवम् आसीत्। नाम मनुः आरभ्य बहवः विशिष्टाः श्रेष्ठाः राजानः वसुन्धरायाः संरक्षणं कृतवन्तः। तेन कारणेन सा अत्यंत प्रीतिं प्रकटितवती। इदानीं शासनार्थं सिंहासने उपविष्टवान् अस्ति रघुः। अतः इतोपि संतोषेण सा स्वकीयं प्रीतिं प्रदर्शयति वसुन्धरा। तदेव श्लोकस्य तात्पर्यम् अस्ति। वसुन्धरायाः भूमादेव्याः प्रीतिः कुत्र अस्ति? रघुमहाराजे अस्ति। नाम पूर्वं न आसीद् वा? पूर्वम् अन्य राजानः शासनं कृतवन्तः। तेषां महाराजानां विषये महाराजेषु तस्याः प्रीतिः आसीदेव। यद्यपि आसीत्, किन्तु तथापि एवमेव न, इतोपि अधिकम् अनन्यपूर्वा अपूर्वरूपेण जाता चेत् यथा भवति। प्रप्रथमं सा आगतवती चेत् कथं भवति? पूर्वमासीत् पुनः तस्याः अनुवर्तिः अस्ति इति न, इदानीम् आगतवती। अतः पूर्वं न आसीत्, इदानीमेव आगच्छति इति चेत् कथं भवति? तादृशम् अत्यन्त नूतनस्वरूपा आसीत् वसुन्धरा। नाम राज्ये तादृशप्रभावः, रघोः प्रतापेन प्रभावः जातः। अतः वसुन्धरा तस्मिन् प्रीतिं स्थापितवती, प्रीत्या आसीत्। अत्र वसुन्धरा इति यदा वदामः, भूमिः इति वदामः, लोकः इति यदा वदामः, केवलं स्थानमिति न, जनाः इति। लोकाः समस्ताः सुखिनो भवन्तु इति वदामः किल। तत्र स्थानमिति अर्थः भवति जनाः अपि। अत्र जनाः रघोः विषये अत्यन्तप्रीतिं प्रकटितवन्तः, प्रीत्या व्यवहारं कृतवन्तः इत्यपि एतस्य श्लोकस्य अर्थः अस्ति। यदा मनुप्रभृतिभिः इति उक्तवान् कालिदासः, प्रथमसर्गे एव कालिदासेन उक्तम् अस्ति, वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीत् महीक्षितामाद्यः प्रणवश्छन्दसामिव। आद्यः आसीत् मनुः। सूर्य वैवस्वत कुले प्रप्रथमः राजा आसीत् मनुः। कथमिव? प्रणवः छन्दसाम् इव। यथा ओंकारः वेदमन्त्राणाम् आरंभे अस्ति, एवं सूर्यकुले आरंभे आसीत् मनुः इति वर्णयति। अतः मनुप्रभृतिभिः इति अस्मिन् श्लोके अस्ति। नाम वैवस्वत मनुः एव प्रथमः मनुः तदारभ्य इत्यर्थः। अतः लक्ष्मीदेवी उपचारं कृतवती, वाग्देवी स्तुतिभिः उपचारं कृतवती, वसुन्धरा अत्यंत प्रीत्या आनन्दम् अनुभूतवती। यदा महाराजः जातः रघुः तदा। एवं श्लोकान् दृष्टवन्तः। इदानीम् एतं श्लोकं दृष्ट्वा समापनं कुर्मः। मनुप्रभृतिभिर्मान्यैः भुक्ता यद्यपि राजभिः तथापि अनन्यपूर्वेव तस्मिन्नासीत् वसुन्धरा।
समयः जातः इति मन्ये। एतावत्पर्यन्तं श्लोकानां पठनं कुर्मः। विशिष्टविवरणम् अग्रिमे वयं पश्यामः। यद्यपि अहं उपमालङ्कारः अनन्तरम् उत्प्रेक्षा इति वदामि, तेषां स्वरूपं लक्षणं किं कथं भवति, कथम् उदाहरणेन अन्वयः अस्ति, एतत् सर्वं विशेषवर्गे पश्यामः। प्रथमं श्लोकानाम् अर्थम् अवगत्य गच्छामः। महान् सन्तोषः, बहवः प्रीत्या श्रद्धया वर्गं प्रति आगच्छन्ति इति ज्ञात्वा महान् आनन्दः अस्ति। मम सौभाग्यमिति अहं चिन्तयामि। अस्माकं सर्वेषां कृतेपि वाग्देवी उपचारं करोति एव। कारणं वयं वाग्देव्याः भाषां पठामः। तथा भगवद्गीता किञ्चिदधीता इति वदामः, एवं वाग्देव्याः भाषा अस्ति संस्कृतभाषा। तस्याः पठनेन सा सन्तुष्टा भवति। निश्चयेन तस्याः अनुग्रहः अस्माकं सर्वेषाम् उपरि भवत्येव। अतः अग्रेपि वयं संस्कृतज्ञानं प्राप्तुं, विशिष्टं ज्ञानं प्राप्तुं तस्याः अनुग्रहं भवत्येव इत्युक्त्वा विरमामि। अतत्तु संस्कृतं जगतु भारतं। नमस्कारः।